धृतराष्ट्रोपाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुरुत्सवः मामका पाण्डवाश्चैव किम कुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् युक्तं दुर्योधनस्तथा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यमपीक्षणु द्यूढां बृहदपुत्रेण तव शिष्येण धीमता अत्र शूरामहे श्वास भीमार्जुनसमायुधि द्युरानो विराटश्च द्रुपदश्च महारथः कृष्णकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुचिः कुन्तिभोजश्च शैवश्च नरपुंसवः युधामन्युश्च विक्रान्त उत्तमौ चाश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथा अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तमा नायका मम सैन्यस्य संज्ञातं तान् प्रणीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समिधिञ्जयः अश्वत्थामाभिकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदत्ते त्यक्तजीविता नानाशस्त्रप्रहरणा सर्वे युद्धविशारदा अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तु न मे तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु हृदः पितामहः सिंहनादं विनद्योच्चै शङ्कं दद्मो प्रतापवान् ततः शङ्काश्च भैर्यश्च पदवानकगोमुखा सहसेवाभ्यमन्यन्त ससप्तस्तु मुरो भवत् तत्तश्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्कौ प्रदध्मतु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय पौण्ड्रं दद्मौ महाशङ्कं भीमकर्मा मृगोदरा अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिर नकुलः सह देवश्च सुघोषमणि पुष्पकौ काश्यश्च परमे श्वास शिखण्डी च महारथ दृष्टद्युम्नो विराटश्च सात्यकीश्च पराजिता द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहो शङ्कान्तोनाष्टानां नवश्च पृथिवी चैव तुमुलो नाधयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कविध्वजस्त्रसम्पादे धनुरुद्यम्य पाण्डव ऋषिकेशं ददा वाक्यम् इदमाहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मे च्युता यावदेता निरीक्षेऽहं योधु कामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे नोच्यमानानवेक्षेऽहं यदेकेऽत्र समागता धार्तराष्ट्रस्य दुर्बुद्धे युद्धे व्यचिकीर्षव सञ्जय उवाच एवमुक्तो ऋषिकेशो राकेश
अग्नयोनुभयोर्मध्ये स्थापयित्वा रथोत्तमम् ईश्वरद्रोणं प्रमुखतः सर्वेषां च महीषिताम् उवाच पार्थपश्यैतां समवेतान् कुरु नीति तत्रापश्यसि तान् पार्थ पितृमः पितामहान् आचार्यान् मातुलान् भ्रातृ पुत्रान् पौत्रान् सहिंसता श्वशुरान् सुहृदश्चैव सेवयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परया विश्वो विषितं निरमब्रवीत् अर्जुन उवाच दृष्टेव स्वजनं कृष्णं युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशिष्यति वेपतिश्च शरीरे मे रोमहर्षश्च जायते गान्धिमं शंसते हस्ता त्वच्चैव परिधर्यते नोन्यवस्थातुं प्रणीयमना निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि अत्वा स्वजनमाहवे न काक्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगे जीविते रवा येषामर्थे काङ्क्षितं नो राज्यं भोगसुखानि च तमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्य पितरः पुत्रास्तदैव च पितामहः मातुरा श्वशुरा पौत्रा शाला सम्बन्धिनस्तथा एतान्नहन्तुमिच्छामि भ्रातुः मनुसुसूरणा अपि त्रैलोक्यराज्यस्य एतो किं नु महीकृते निहत्य कार्तराष्ट्रान् प्राप्येति स्यात् जनार्दन पापमेवाश्रयेणस्मान् हत्वैतानादकायिनः तस्मान् मारा वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं हि गतं हत्वा सुखिनश्याम मानव यदपेदेन पश्यन्ति लोभो वहत चेतसा पुरक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापा तस्मान्निवर्तितुं पुरक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन पुरक्षये प्रणश्यन्ति कुलधर्मासनातना धर्मे नश्ये कुलं धृत्सम् अधर्मो विभवर्धिता अधर्मा विभवा कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाशु आश्रेय जायते वर्णसङ्कर सङ्करो नरका एव कुलज्ञानां कुलस्य च पतन्ति पितरो येषां युक्तपिण्डोदकप्रिया दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्साह्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां च राजना नरके नियतं वासो भवतीत्यं शुश्रुमा अहो भगवत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणय धार्तराष्ट्रारणे हन्युस्तन्ने क्षेमतरं भवे सञ्जय उवाच एवम् उवाचुनः सङ्ख्ये रथोपस्थौ पादिशत् विसृज्य सशरणं चापं शोकसन्दिग्धमानसा ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे
श्री कृष्ण अर्जुन संवादे अर्जुन विषाद योगो नाम प्रथमो